नमस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप् सीताशक्तिः श्रीमद्हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूदसीतामुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम्। स्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम्। सासितूणधनुर्बाणपाणिं नक्तं चरान्तकं स्वलिलीलया जगत्त्रातुमाविर्भूतमजं विभुम्। रामरक्षां पतेत् प्राज्ञः पापघ्नीं सर्वकामदामं शिरो मे राघव पातु फालम्। फालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरत्वं सीनाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटिं पातु सक्थिनी हनुमत्प्रभुः ऊरू रघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जम्घे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽयखिलं वपुः। एतां रामबलोपेतां रक्षाम्यहिः सुकृतिपटे सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमाचारिणश्चत्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगच्चैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर तथा लिखितवान् प्रातः प्रबुद्धौ बुधकौशिकः। आराम कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां राम श्रीमान् सनः प्रभुः।
सम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ हलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघूत्तमौ बद्धसच्चाखरशा विषस्पृशा वक्षयोषु वडसासन्दिनौ भक्षिणो इव रामलक्ष्मणौ पतः मखिसदैव लक्षदा सन्मद्धनुत्तमती क्रट्टे चापमानघर्युगो द्रच्छन्मनोगकान्नश्च ननोदतो वैश्ववथम् रामो दाशरथिशूरो लक्ष्मणानुचरो बले काकुत्सो पुरुषः पौनः केसल्लीयो रघोत्तमवल् वेदान्तवेद्यो यद्देशे कोलालपुरुषोत्तम जानकीवल्यतल श्रीमवलत्रवीय पराक्रमः उत्थितादिजतेतिलजो मित्थक्कः शखलादितः वष्टुमेधाग्रः कुल्लोसौकात्तोदि वसंशयः रामं दूर्वादरश्यामं पद्माझं पीतवाससं स्किन्नकेनाकथरत्ते तैर्नके सरसारिरोलनः रामं लक्ष्मणपूर्वजं रघुवरं सीताभ्यकिं सुन्दरं काकुत्स्थं करोगानमं गुणनिखेरितकप्रियं खारलितम् राजेन्द्रं सत्तिवम् अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप् सीताशक्तिः श्रीमद्हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूदसीतामुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् स्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासितूणधनुर्बाणपाणिं नक्तं चरान्तकम् स्वलिलीलया जगत्त्रातुमाविर्भूतमजं विभुम् रामरक्षां पतेत् प्राज्ञः पापघ्नीं सर्वकामदामं शिरो मे राघव पातु फालम् फालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता
चकारमुकः करौ सीतापतिः पातु हृदयं जावदज्ञजित् मध्यं पातु खरत्वं सीनाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु सक्तिनी हनुमत्प्रभुः ऊरू रघूत्तमः पातु रक्षकुलविनाशकृत् जानुनी सेतुकृत् पातु जम्घे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽयखिलं वपुः एतां रामबलोपेतां रक्षाम्यहि सुकृतिपटे सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमाचारिणश्चत्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरे अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यथा स्वप्ने राम रक्षामि मां हर तथा लिखितवान् प्रातः प्रबुद्धौ बुधकौशिकः आराम कल्पवृक्षाणां विराम सकलापदाम् अभिरामस्त्रिलोकाणां राम श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ हलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मता रक्षकुलनिहन्तारौ त्रायेतां नो रघूत्तमौ बद्धसज्जा खरशा विषस्पृशा वक्षयोषु वडसासन्दिनो भक्षिणो इवो रामलक्ष्मणौ पतः मखिसदैविवक्षदा सन्मद्धनुक्तवती क्रट्टे चापमानघर्युगो द्रच्छन्मनोगकान्नश्च ननोदतो वैश्ववथम् रामो दाशरथिशूरो लक्ष्मणानुचरो बले काकुत्सो पुरुषः पौनः केसल्लीयो रघोत्तमवल् वेदान्तवेद्यो यद्देशे कोलारपुरुषोत्तम जानकीवल्यतल श्रीमवलत्रवीय पराक्रमः उत्तेतानिजतेतिलजो मित्थक्कः शखलादितः वश्रुमेधाग्रः कुल्लोसौगात्तोदि वसंशयः रामं दूर्वादरश्यामं पाक्माझं पीतवाससं स्किन्नकेनाकथरत्ते तैर्नके ससारिरोलनः रामं लक्ष्मणपूर्वजं अघ्वनं सीताभ्यकिं सुन्दरं कातुत्स्थं करोहानमं गुणनिखेरितप्रियं खारलितम्